कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्तजगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। मातः समस्तजगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले। विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि। आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाब्ज भव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति। भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केलिशुकाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्चा गायत्यनन्तचरितं तव नारदोऽपि। भाषा समग्रमसकृत्करचाररम्यम् शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम्। योषागणेन वरदध्नि विमध्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो। श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्च सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति। श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। घाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्थयन्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरिस्वर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवाधिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात। श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठगोल नृसिंहवर्णिन् स्वामिन् परश्वथ तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूप। श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गघनसारसुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठान्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुतेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः। श्रीवैष्णवाः सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवरः समहर्षयस्ते सन्तः सनन्दनमुखास्तवथ योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिलिङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिलिङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। ॐ।